द्वितीयसूत्रं समाप्तमस्ति खलु। तृतीयसूत्रम्। योगश्चित्तवृत्तिनिरोधः इति द्वितीयसूत्रं समाप्तम्। इदानीं तदवस्थे चेतसि विषयाभावात् बुद्धिबोधात्मा पुरुषः किं स्वभावः? तदवस्थे चेतसि नाम निरुद्धावस्था के चित्ते सति निरुद्धावस्थायां चित्तं यदा तिष्ठति तदा विषयाभावात् विषयः एव न तिष्ठति इति कारणात्, यतोहि बुद्धिः यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तम् अर्थानां ग्रहणं करोति, विषयाणां ग्रहणं करोति। बुद्धिः एव निरुद्धा भवति चेत् अर्थानां ग्रहणं कर्तुं तत्र साधनं किमपि न भवति। तदा पुरुषः किं स्वभावः? पुरुषः आत्मा। पुरुषः किं स्वभावः? कीदृक् स्वभावयुक्तः भवति? पुरुषश्च कीदृशः? बुद्धिबोधात्मा। बुद्धिबोधात्मा नाम बुद्धेः बोध एव स्वरूपम् इति मन्यते, स्वस्वरूपम् इति मन्यते। बुद्धिबोधात्मा पुरुषः। बुद्धौ यादृशबोधः तिष्ठति तादृशबोधः मम इति मन्यते। अस्माकं जीवनमपि इत्थमेव अस्ति। पुरुषः बुद्धौ स्थितम् अनुभवं स्वानुभवं मन्यते। तथैव बुद्धिबोधात्मा पुरुषः किं स्वभावः निरुद्धावस्थायाम् इति प्रश्ने इदानीं वदति तदा द्रष्टुः स्वरूपेवस्थानम्। द्रष्टा नाम अत्र पुरुषः आत्मा। द्रष्टृशब्दः आत्मवाचकः। द्रष्टा पुरुषः आत्मा। सः स्वरूपे तिष्ठति। तदा द्रष्टुः स्वरूपे अवस्थानं भवति। पुरुषस्य स्वरूपं तत् सच्चित् स्वरूपम् इत्युच्यते। सच्चित् आनन्दः इति अत्र पुरुषस्य स्वरूपमस्ति। तथैव अत्र प्राधान्येन चित्स्वरूपमेव गृहीतमस्ति। ज्ञानस्वरूपः आत्मा इति गृहीतमस्ति योगशास्त्रे। किन्तु सर्वमेव अस्य अस्त्येव। नित्यसत्ता सत् इति शब्देन उच्यते। स्वरूपात्मकं ज्ञानं चित् इत्युच्यते। निरुपाधिकं स्वस्वरूपात्मकं ज्ञानं चित्। आनन्दः निर्विषयानन्दः आनन्दः इति भवति। सोऽपि स्वरूपः। आत्मस्वरूप एव सः आनन्दः। लोकजीवने अस्माभिः प्राप्यमाणः आनन्दः विषयानन्दः। विषयमेकं साधनीकृत्य सिद्धः आनन्दः। तस्मात् तदभावे आनन्दोऽपि न तिष्ठति। विषयः यदा न तिष्ठति तदा आनन्दोऽपि न तिष्ठति। वैषयिक आनन्दः। स्वरूपानन्दश्चेत् सः शाश्वतः। गमनागमनं तत्र न भवति। अहेयम् अनुपादेयम् इत्युक्तमस्ति खलु। आत्मस्वरूपं नाम तत् त्याज्यमपि नास्ति ग्राह्यमपि नास्ति, स्वतः सिद्धत्वात्। तदा नाम निरुद्धावस्थायां द्रष्टुः स्वरूपे अवस्थानं भवति। स्वस्वरूपे एव स्थितिः भवति। तर्हि सम्प्रति कीदृशः अस्ति इति सः इदानीं दर्शयति। स्वरूपप्रतिष्ठा तदानीं चितिशक्तिः यथा कैवल्ये। कैवल्यम् इति शब्दः अयं योगशास्त्रे सांख्यशास्त्रे च प्रधानतया प्रयुज्यते। अन्यत्रापि क्वचित् प्रयोगः अस्ति। कैवल्यशब्दः मोक्षवाचकः अस्त्येव। मोक्षवाचकत्वेनैव अत्र कैवल्यशब्दस्य प्रयोगः अस्ति। केवलः आत्मा यदा भवति तदा अस्य
अवस्था कैवल्यम इत्युच्यते। केवलः इत्यस्य कः अर्थः इति चेत् स्वद्वितीयाभावः यस्य अस्ति सः केवलः, स्वद्वितीयानुभवः यस्य न भवति, केवलं स्वमात्रम् अनुभवति सः केवलः, स्वभिन्नम् अनुभवति चेत् सः अकेवलः। लोकेपि व्यवहारे अस्माभिरेव उच्यते खलु, केवलं जलं ददातु, केवलं जलं नाम जलभिन्नं न ददातु इत्येव अर्थः। केवलशब्देन जलभिन्नस्य व्यवच्छेदः भवति, अत्रापि तथा एव आत्मभिन्नस्य व्यवच्छेदः केवलशब्देन भवति। केवलः आत्मा, तस्य अवस्था एव कैवल्यम्। कैवल्यं मोक्षः इत्युच्यते। मोक्षावस्थायां पुरुषः स्वस्वरूपे तिष्ठति, तद्वत् निरुद्धावस्थायामपि पुरुषः स्वरूपे तिष्ठति इति इदानीं भाष्यकारः वदति। यथा कैवल्ये चितिशक्तिर्नाम पुरुषः, चितिशक्तिः, चितिः, चैतन्यं, पुरुषः, आत्मा इत्यादयः शब्दाः पर्यायशब्दाः इति अत्र प्रसिद्धिः अस्ति। चितिशक्तिर्नाम आत्मा एव, चितिशक्तिः, चितिः चैतन्यं, चितिः चैतन्यं, चितिः एव चितिशक्तिः, ज्ञानशक्तिः। ज्ञानं नाम तत् लौकिकं ज्ञानं नास्ति, लौकिकं ज्ञानं नाम वैषयिकं ज्ञानमेव भवति। विषयं विना यत्किञ्चित् ज्ञानं लोके न भवति। विषयाकारेणैव ज्ञानमत्र उत्पद्यते। यतोहि समग्रं जगत् नाम नामरूप रूप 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 रूपोपात्मकमिति कारणात् तद्विना अत्र ज्ञानं न भवति। तत् विना ज्ञानं तत् पुरुषस्वरूपं। तादृशः पुरुषः सः चितिशक्तिः इत्युच्यते। चितिशक्तिः तदानीं स्वरूपप्रतिष्ठा भवति। स्वरूपे प्रतिष्ठा यस्याः सा स्वरूपप्रतिष्ठा इति समासः अत्र अस्ति। स्वरूपे प्रतिष्ठा अस्ति यस्याः चितिशक्तेः, सा चितिशक्तिः स्वरूपप्रतिष्ठा। व्युत्थानचित्ते तु सति तथा भवन्ति न तथा। व्युत्थानचित्ते तु सति तथा भवन्ति न तथा। सत्यम्। पुरुषस्य चित्तस्य व्युत्थानं यदा भवति, व्युत्थानं नाम चित्तस्य वृत्त्याकारेण अवस्थानं व्युत्थानं। वृत्त्याकारेण चित्तं यदा अवतिष्ठते तदा जाग्रत् अथवा स्वप्नः अथवा सुषुप्तिः इति या काचित् अवस्था भवति। अर्थात् चित्तम् उत्थितमस्ति, चित्तमिदानीं जागरूकमस्ति, सव्यापारमस्ति इत्यर्थः। व्युत्थानचित्ते सति तथा भवन्ति न तथा इति उक्तवान्। एतत् बहु सम्यक् उक्तवान् भाष्यकारः। व्युत्थानावस्थायां चित्तं यदा सौवृत्तिकं तिष्ठति, अर्थात् जागृताद्यवस्थायां तिष्ठति, इदानीं स्मः खलु, तद्वत् चित्तं यदा तिष्ठति तदा पुरुषः कीदृशः इति चेत् पुरुषः वस्तुतः स्वरूपप्रतिष्ठः एव। स्वरूपप्रतिष्ठः सन्नपि स्वरूपं नानुभवति इति कारणात् स्वरूपे नास्ति नास्ति इति लोके उच्यते। तस्मात् व्युत्थानचित्ते सति तथा अस्ति चेदपि तथा नास्ति पुरुषः। तथा अस्ति चेदपि नाम कः अर्थः इति चेत् स्वरूपे स्थितोपि स्वरूपे न तिष्ठति। स्वरूपे न तिष्ठति नाम स्वरूपानुभवं न प्राप्नोति। तर्हि एतत् किम् अस्ति? एतत् स्फटिकमणेः सान्निध्ये जपापुष्पं यदा कुर्मः तदा
जपापुष्पस्य वर्णः स्फटिकमणौ भवति। जपापुष्पमेव यदा पूर्णतया निष्कासितम् अस्मात् स्तनात् तदा केवलः अयं स्फटिकमणिः केवलः एव स्वरूपम् अनुभवति। स्फटिकमणेः यः मूलवर्णः अस्ति सः वर्णः वस्तुतः तेनैव अनुभूयते। इदानीं जपापुष्पं पार्श्वे स्थापयामश्चेत् स्फटिकमणिः तथा अस्ति चेदपि तथा नास्ति। स्फटिकमणेः वस्तुतः परिवर्तनं यत्किञ्चित् न जातमस्ति, परिवर्तितः नास्ति सः। परिवर्तितश्चेत् स्वरूपं न प्राप्नोति। यत् परिवर्तते तत् स्वरूपं न प्राप्नोति। परिणामस्य अयं दोषः अस्ति। यदि आत्मा परिणामी इति स्वीक्रियते तर्हि सः नश्वरो भवति। अनश्वरः पदार्थः आत्मा, तस्मात् तत्र परिवर्तनस्य गन्धमात्रमपि न कल्पनीयम्। अतः जपापुष्प उपाधिसत्त्वे अपि स्फटिकमणिः स्फटिकमणिः एव, न अन्यः सः। एवं आत्मनः बुद्ध्युपादौ सति आत्मबुद्ध्योः अन्योन्य उपरागः इति शब्दः अत्र योगशास्त्रे प्रयुज्यते। अद्वैतादिग्रन्थे अध्यासः इति प्रयुज्यते। अन्योन्य अध्यासः, अन्योन्य उपरागः, उपरक्तता। अस्य धर्मः अत्र, अस्य धर्मः अत्र च कल्पितो भवति। एवं कल्पितावस्थायामपि पुरुषः पुरुष एव, चैतन्यं चैतन्यमेव। पुरुषः जडो न भवति बुद्ध्यादिवत्। तदेव वर्णयन्नत्र व्युत्थानचित्ते सति चित्तं यदा इत्थं पुरुषस्य पार्श्वे सान्निध्यं प्राप्नोति जागृतादि अवस्थायां तदा अन्योन्योपरागः अस्ति चेदपि पुरुषस्तु चैतन्यरूपी एव, न जडः। बुद्ध्युपाधिः अस्ति चेदपि, किन्तु बुद्ध्युपाधिकारणात् स्वरूपं नानुभवति इति कारणात् न तथा इत्युक्तवान्। तथा अस्ति चेदपि न तथा। यथा शास्त्रेषु तत्त्वमसि इत्यादि वाक्येन कश्चिदर्थः स्फुरति अस्माकं मनसि। अहं ब्रह्मास्मि इत्यादि वाक्येन अहं ब्रह्मास्मि इति श्रुतिस्तु ज्ञापयति त्वं ब्रह्म एव इति। वयमनुभवामः अहं मानवः अस्मि इति। तर्हि अहं मानवः अस्मि इत्यनुभवसमकालेऽपि वस्तुतः ब्रह्मत्वमित्येव सत्यम्। तस्मात् ब्रह्मत्वम् अस्ति चेदपि तथा नानुभवामः अज्ञानकारणात्। अत्रापि एवमेव व्युत्थानचित्ते तु सति तथा भवन्ति नाम स्त्रीलिङ्गशब्दः चितिशक्तिः इति कारणात् चितिशक्तिः तथा वर्तमाना अपि न तथा विद्यते। अर्थात् बुद्ध्युपरक्ततया एव विद्यते इत्यर्थः। बुद्ध्युपरक्ततया एव अस्ति। किन्तु पुरुषस्य हानिर्न वक्तव्या। बुद्ध्युपाद्यनुसारं पुरुषः परिवर्तितो भवति इति स्वीक्रियते चेत् पुरुषः नश्वरः इति भवति। यत् जायते अस्ति इत्यादि शब्दैः जायते अस्ति वर्धते इति वा वर्धते, विपरिणमते, अपक्षीयते, नश्यति इति षड्भावविकाराः ये वर्णिताः सन्ति ते वस्तुतः आत्मनस्तु न भवन्ति। तर्हि षड्भावान् ये प्राप्नुवन्ति ते नश्वरपदार्थाः एव। अतएव आत्मा न जायते न म्रियते इत्युक्तं गीताग्रन्थे। तर्हि आद्यन्तभावयोः निषेधात् मध्यवर्तिनः भावाः अपि निषिद्धाः इति भाष्यकारैरुक्तम्।
न जायते न म्रियते। तेन एव आत्मनि यत्किंचित् परिवर्तनं न भवति। व्युत्थानचित्ते तु सति तथापि भवन्ति न तथा। एतावदेव अत्र भाष्यमस्ति। तस्मात् पुरुषस्य बुद्ध्युपाद्यवस्थायामपि स्वरूपच्युतिर्न भवति इत्यर्थः। स्वरूपच्युतिर्नास्ति चेदपि बुद्ध्युपाधिकारणात् स्वरूपं नानुभवति। तथा भवन्ति न तथा एवम् उक्तवान्। तर्हि तदा निरुद्धावस्थायां तु स्वरूपे पुरुषः तिष्ठति। अनिरुद्धावस्था नाम अनिरुद्धः इति कश्चित् विष्णुगणे कश्चित् अनिरुद्धः इति देवः अस्ति, सः नास्ति। अनिरोधावस्थायाम् अर्थात् चित्तवृत्ति सत्वे पुरुषः कीदृशः? अत्रैव शास्त्रार्थः सम्यक् उक्तः। अत्र सूत्रद्वये सम्यक् उक्तमस्ति। कथं तर्हि दर्शित विषयत्वात्? इदानीं प्रश्नः, बुद्धिद्वारा विषयाः पुरुषं प्रति दर्श्यन्ते, तदा पुरुषः कीदृशः इति प्रश्नः। तस्य उत्तरं वृत्तिसारूप्यम् इतरत्र इति। इतरत्र नाम निरोधावस्था भिन्नावस्थासु, निरोधावस्थातः भिन्नावस्थाः याः स्युः तासु इतरत्र, अर्थात् व्युत्थानचित्ते इत्यर्थः। व्युत्थानचित्तं नाम उत्थितं चित्तं, सव्यापारं चित्तं। निरुद्धावस्थायां तत् व्यापपारमेव भवति चित्तम्। इतरत्र निरोधभिन्नावस्थासु वृत्तिसारूप्यं पुरुषस्य भवति, चितिशक्तेर्भवति। वृत्तिसारूप्यं, वृत्तिर्नाम चित्तवृत्तिः, सारूप्यं नाम सादृश्यं। वृत्तिसारूप्यं भवति। वृत्तिसारूप्यम् इतरत्र। तत् भाष्यकारेण उक्तमस्ति अत्र। व्युत्थाने याः चित्तवृत्तयः तदविशिष्टवृत्तिः पुरुषः। व्युत्थाने याः चित्तवृत्तयः सन्ति, व्युत्थानावस्थायां याः चित्तवृत्तयः सन्ति, तदविशिष्टः नाम तदभिन्नः, तदभिन्न वृत्तिः पुरुषः। विशिष्टं नाम भिन्नम्, अविशिष्टं नाम अभिन्नम्। तर्हि चित्तवृत्त्याकारः एव पुरुषाकारः तदा भवति। तर्हि अत्र किम् अस्ति? यदा पुरुषः बुद्धौ वृत्तिमनुभवति अथवा अंतःकरणे यां काञ्चित् वृत्तिमनुभवति, वृत्तिशब्दस्य अर्थः अपि इत्थमस्ति, वर्तते अस्यां चित्तम् इति। यदाकारेण चित्तं वर्तते तस्याः वृत्तिः इति नाम। यस्मिन् काले यदाकारेण चित्तं तिष्ठति तस्याः वृत्तिः इति नाम। यथा कश्चित् क्रुद्धः अस्ति चेत् क्रोधाकारेण अस्य चित्तमस्ति, तस्मात् तत्र चित्तम् इदानीं क्रोधाकारेण तिष्ठति इति कारणात् अस्यां वृत्तौ चित्तमस्ति इत्युच्यते। अर्थात् वृत्त्याकारः एव तत्र चित्ताकारः। चित्ते पुनः वृत्तिः इति वस्तुतः नास्ति, प्राक्टिकली तथैव। वृत्त्याकारेणैव चित्तं। वृत्तिभिन्नं चित्तं चेत् निरुद्धं भवति।
वृत्तिं विना चित्तं नैव सम्भवति। तस्मात् चित्ते इत्थमुच्यते, चित्ते यादृश चित्तवृत्तिरस्ति तत्स्वरूपः आत्मा। चित्ते यत्किञ्चित् भवतु अस्माकम्, अहं चैत्रः इति चित्ते भवति वस्तुतः, चित्तवृत्तिः चित्ते अस्ति। इदानीं पुरुषस्य अहं चैत्रः इति अनुभवः, अत्र यादृश बुद्धिवृत्तिर्भवति तथा पुरुषः मन्यते। तो ये बुद्धिः पुरुषस्य ज्ञानसाधनं, ज्ञानोपकरणं बुद्धिः। बुद्धौ प्राप्तम् अहं मम इत्येव मन्यते पुरुषः। तस्मात् वृत्तिसारूप्यं पुरुषः। अहं स्थूलः इत्यस्ति चेत् पुरुषः अहं स्थूलः इति मन्यते। बुद्धौ अहं कृशः इति चेत् कृशः इति पुरुषः मन्यते। अतः बुद्धिसारूप्यं बुद्धौ यथा अस्ति तथैव पुरुषः स्वस्वरूपम् अनुभवति। एतदेव अत्र वक्तव्यमस्ति वस्तुतः। व्युत्थानचित्ते याः चित्तवृत्तयः, व्युत्थानकाले याः चित्तवृत्तयो जायन्ते तदविशिष्टवृत्तिः तदेकवृत्तिः तदभिन्नाकारः पुरुषः। पुरुषस्य अन्याकारः कश्चित् न भवति। एतदेव अन्यान्यशास्त्रग्रन्थेषु अन्यान्यरीत्या उक्तमस्ति। विशिष्य अद्वैत वेदान्ते एवमेव अस्ति। तत्र भामती व्याख्याने जपास्फटिकमणि दृष्टान्तः एव उक्तः अस्ति भामत्याम्। अपि च अन्योन्याध्यासस्तु अस्ति एव अद्वैते। अन्योन्याध्यासः अयमेव तस्य किञ्चित् परमस्ति। अत्र पुरुषस्य छाया बुद्धौ, बुद्धेः छाया पुरुषे इत्येवम् अन्योन्यधर्मः आरोपितः अस्ति इति उच्यते। एतस्मात् कारणात् जडा बुद्धिः सव्यापारा भवति, कार्यपरा भवति। पुरुषमेकं विहाय अन्ये सर्वे एव जडाः। महत्तत्वादारभ्य अहंकारः, मनः, इंद्रियाणि, विषयाः अथवा तन्मात्राणि, पंचभूतानि, तेषां कार्याणि, एवं यत्किंचित् भवतु तत् सर्वं जडं भवति। स्वयं कार्यसामर्थ्यं नास्ति, किन्तु पुरुषस्य सान्निध्ये कार्यं करोति। तत्र पूर्वं किम् अस्ति? बुद्धिः जडपदार्थः, पेपर् वदेव। एतत् पत्रं यथा अस्ति तद्वदेव बुद्धिः। अस्य इदानीं किमपि सामर्थ्यं नास्ति, फेन् वत् किमपि नास्ति तस्य इदानीं। विद्युत् प्रवाहः यदा आरभ्यते तदा पेन् मध्ये कार्यारम्भः भवति। विद्युत् नास्ति चेत् किमपि कार्यम् अत्र नास्ति। विद्युत् अस्ति चेत् क्रिया आरभ्यते। भ्रमणकर्तृत्वं प्यान् मध्ये तदा वयं कल्पयामः। भ्रमणकर्तृत्वं वस्तुतः अस्य सामर्थ्यात् नागच्छति। एवं बुद्धिः अस्माभिः एवमुच्यते संकल्पविकल्पात्मकं मनः, अध्यवसायात्मिका बुद्धिः। एवमुच्यते अध्यवसायः निश्चयः। निश्चयं कर्तुं सामर्थ्यं कुतः प्राप्तम् इति चेत् पुरुषादेव प्राप्तम् अस्ति। पुरुषस्य सान्निध्ये तत् एक्टिव् भवति। पुरुषः नास्ति चेत् एक्टिव् न भवति।
तद् अस्ति चेत् तद्भवति, अन्यथा न भवति। एवं पुरुषस्य सान्निध्ये सामर्थ्यं प्राप्य पुरुषोपरि एव छायाम् उत्पादयति, प्रभावम् उत्पादयति बुद्धिः। एतत् पूर्वं वर्गे मया उक्तमासीत्। कम्बलादीनाम् आच्छादनं वयं कुर्मः शैत्यकाले। कम्बलस्य आच्छादने कृते सति अस्माकम् औष्ण्यम् अनुभूयते। एतद् औष्ण्यं कम्बलधर्मः नास्ति। कम्बलम् अस्माकमेव धर्मः अस्ति, देहस्य अयं धर्मः न। औष्ण्यम् औष्ण्यं कम्बलधर्मः नास्ति, देहस्य धर्मः। तर्हि अत्र कम्बलस्य किं पात्रं? कम्बलस्य पात्रं तावदेव अस्माकम् औष्ण्यं गृहीत्वा अस्माकं कृते एव ददाति, प्रभावम् उत्पादयति। कम्बलम् अधिकं भवति चेत् स्वेदः अपि आगच्छति। तर्हि अस्माकम् औष्ण्यं गृहीत्वा अस्माकमेव पुनः उष्णाधिक्यं जनयति। जडपदार्थः वस्तुतः एव पुरुषादेव कार्यसामर्थ्यं प्राप्य पुरुषे एव प्रभावं जनयति बुद्धिः। प्रभावः कः इति चेत् इदानीम् अस्माभिरनुभूयते। अहं स्थूलः, वृषः, गच्छामि, एतत् सर्वं वयम् अनुभवामः खलु, पठामि। सर्वं वस्तुतः बुद्धौ भवति। बुद्धिस्थं कार्यम् आत्मा मम इति मन्यते। अत्र कश्चित् विषयः अस्ति, अहङ्कारः इति कश्चित् पदार्थः अत्र अस्ति। अहङ्कारः एव कनेक्टर् अस्ति। अहङ्कारः एव अभिमानः अस्ति। तत्कारणात् अहङ्कर्ता इति बुद्धिम् उत्पादयति पुरुषे। स्पष्टतया एव उक्तमस्ति, अहङ्कार विमूढात्मा कर्ताहमिति मन्यते इति। एवं बुद्धिः पुरुषे किञ्चित् मौढ्यं जनयति। तस्मात् यावत्पर्यन्तं बुद्ध्युपाधिः तिष्ठति तावत्पर्यन्तं पुरुषः स्वस्वरूपं नानुभवति। स्वरूपानुभवः अस्य न सिद्ध्यति। ततः परं किं कथयति पश्यामः। तथा च सूत्रम् एकमेव दर्शनं ख्यातिरेव दर्शनम् इति सत्यम्। एकमेव दर्शनं ख्यातिरेव दर्शनम्। एतत् शिकाचार्यस्य सूत्रम् इत्युच्यते। पञ्चशिकाचार्यः इति कश्चित् आसीत्। सांख्यशास्त्रे एवमुच्यते, कपिलस्य शिष्यः आसुरिः, आसुरे शिष्यः पञ्चशिखाचार्यः इति उच्यते। पञ्चशिखाचार्यः महाभारतादिग्रन्थेषु अपि उल्लिखितः अस्ति। एते सांख्याः ये सन्ति, एते सांख्याः अर्थात् ईश्वरकृष्णेन प्रवर्तितं यत् सांख्यम् अस्ति, तत्र वयं सांख्याः ये ब्रूयुः ते वस्तुतः कापिलाः न भवन्ति। कपिलेन उक्तं सांख्यं न तादृशम्। कपिलेन उक्तं सांख्यमेव अधिकाधिकतया स्वीकृत्य स्वबुद्ध्यापि सांख्यं कल्पयित्वा सांख्यशास्त्रं नाम एवमस्ति इति सम्प्रति प्रदर्शयन्ति। सांख्यशास्त्रं नाम तादृशं नास्ति। सांख्यशास्त्रं नाम पूर्वतः एव तत् अध्यात्मविद्या इत्यर्थे प्रयुज्यते स्म। तत्र वैदिकम् अद्वैतदर्शनमेव अस्ति। तादृशञ्च सांख्यशास्त्रं महाभारतादिग्रन्थेषु अद्यापि उपलभ्यते। कपिलः एव तत्र वक्ता। कपिलस्तत्त्वसङ्ख्याता, भगवान् आत्ममायया, विष्णोरवतारः खलु सः कपिलः। सः द्वैतात्मकं सांख्यं नैव प्रतिपादयति। एतत् सांख्यशास्त्रस्य खण्डनकाले भाष्यकारैरपि शारीरिकभाष्ये स्पष्टीकृतमस्ति। तत्र
एवं भाष्यवाक्यं न स्मरामि, भाष्यवाक्यमेव अस्ति या तु श्रुतिः कपिलस्य जानाति शयं प्रदर्शयन्ती प्रदर्शिता इति वाक्यम् आरभ्यते। कपिलः ज्ञानं धारयति इति श्रुतिवाक्यमस्ति। तया श्रुत्या प्रतिपादितः कपिलः यः अस्ति सः ईश्वरकृष्णसाङ्ख्येयादिषु यः कपिलः इत्युच्यते सः न भवति इति उक्तम्। कपिलः भिन्नः। तर्हि अत्र एवं वक्तुं शक्यते यत् ईश्वरकृष्णेन साङ्ख्यशास्त्रं प्रवर्तितमस्ति ग्रन्थद्वारा। सः किं कथयति, अस्माकं साङ्ख्यशास्त्रमपि कापिलदर्शनमेव अस्ति इति सः कथयति। किन्तु विष्णोरवताररूपी कपिलः इति कश्चिदस्ति। सः साङ्ख्यशास्त्रस्य प्रवर्तनार्थमेव आगतः इत्यपि पुराणादिग्रन्थे वर्ण्यते। कपिलः अपि च पंचमः कपिलो नाम सिद्धेशः कालविप्लुतं प्रोवाचासुरये साङ्ख्यं तत्त्वग्रामविनिर्णयम् इत्यपि अस्ति। आसुरिप्रभृतिभ्यः सः साङ्ख्यमुक्तवान् इति। तच्च साङ्ख्यं कीदृशम् इति चेत् साङ्ख्यशास्त्रं कपिलः स्वयं प्रतिपादयति। तत् प्रतिपादनम् अवलोकयामश्चेत् तत् शुद्धं वैदिकं दर्शनं। तत्र ईश्वरकृष्णसाङ्ख्यकारिकायां यादृश अर्थः नास्ति, तादृश अर्थः नास्त्येव। अद्वैतदर्शनं यथा प्रतिपादयति तथैव कपिलः अपि प्रतिपादयति। तर्हि अत्र विष्णु अवताररूपी कपिलः यः अस्ति तस्य साङ्ख्यं भिन्नमेव अस्ति। तादृशसाङ्ख्यमस्तीति कारणादेव कृष्णादिभिरपि साङ्ख्यं साख्यं साङ्ख्ययोगः इत्यादि शब्द एव प्रयुक्तः अस्ति। एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। ईश्वरकृष्णस्य साङ्ख्यमाश्रित्य तन्न उक्तम्। शंकराचार्य अत्र स्पष्टतया उक्तमस्ति साङ्ख्यं नाम परमार्थ वेदान्तः इति साङ्ख्यशब्दस्य अर्थः उक्तः। क्षेत्रक्षेत्रज्ञयोगे तु साङ्ख्यं नाम अहमात्मा एते शरीराणि च मत्तः भिन्नानि इति चिन्तनं साङ्ख्यम् इति उक्तमस्ति क्षेत्रक्षेत्रज्ञयोगे। तस्मात् साङ्ख्यम् एतद् भिन्नं साङ्ख्यं, किन्तु एषः किं करोति, एषः लोके प्रतिष्ठां प्राप्तुं कापिलसाङ्ख्यमेव अस्माकं साङ्ख्यं, मया उक्तं साङ्ख्यम् इति निरूपयति। किन्तु तत् ट्विस्ट् कृत्वा तेन कृतमस्ति। प्रतिष्ठां प्राप्तुम् इति एकम्, अन्यथा कपिलः इति कश्चित् भिन्न एव भवितुम् अर्हति, तस्य साङ्ख्यं स्यात् तत्। किन्तु अयं ग्रहीतुं न शक्यते। तस्मात् साङ्ख्यस्य खण्डनं भाष्यकारैः यैः क्रियते तत् साङ्ख्यस्य खण्डनं नाम एतस्य साङ्ख्यस्य खण्डनं नास्ति, एतस्य साङ्ख्यस्य खण्डनं। ब्रह्मसूत्रभाष्ये तु साङ्ख्यस्य खण्डनमस्ति, तस्य साङ्ख्यस्य खण्डनम् ईश्वरकृष्ण आदिभिः यादृशं साङ्ख्यम् अस्माकं पुरस्ताद् उपस्थापितमस्ति तादृशं साङ्ख्यं न युक्तम् इत्येव खण्डनमस्ति। तत्र पञ्चशिखाचार्यः इति साङ्ख्यशास्त्रे प्रसिद्धः। साङ्ख्ये यत् तत्त्वं निश्चीयते तदेव योगेपि स्वीक्रियते। तस्मात् साङ्ख्ययोगः इत्यपि नामधेयमस्ति। अपि च योगशास्त्रस्य सेश्वरसाङ्ख्यम् इत्यपि अन्यत् नामधेयमस्ति। सेश्वरसाङ्ख्यम् इत्यस्ति खलु। ईश्वरकृष्णस्य साङ्ख्यशास्त्रादिषु ईश्वरः नाङ्गीकृतः अस्ति। ईश्वरकृष्णसाङ्ख्ये ईश्वरः नास्ति।
ईश्वर एव तस्य नाम, किन्तु तत्र ईश्वरः नास्ति। किन्तु योगशास्त्रे ईश्वरः अस्ति। तस्मात् तत्र ईश्वर अङ्गीकारयुक्तं साङ्ख्यमिति कारणात् सेश्वरसाङ्ख्यम् इति उच्यते। तत् ईश्वरार्थमेव पञ्चशाणि सूत्राणि सन्ति अत्र योगशास्त्रे। तस्मात् एतत् साङ्ख्यशास्त्रं किञ्चित् विलक्षणं साङ्ख्यशास्त्रं, तदेव अस्माकं पूर्वपक्षत्वेन सम्प्रति अस्ति। किन्तु इदं साङ्ख्यशास्त्रं पूर्वपक्षत्वेन न तिष्ठति। एतत् महाभारते, भागवते, पुराणे अपि अन्यत्र अन्यत्र उपलभ्यते। कपिलोक्तं साङ्ख्यम्। अतः गीतादिग्रन्थेषु साङ्ख्य साङ्ख्य साङ्ख्यं साङ्ख्यम् इत्येव शब्दः आगतः अस्ति। आधुनिककाले अवलोकयामश्चेत् ईश्वरकृष्णस्य साङ्ख्यं वा इति प्रतीतिः स्यात्, किन्तु पूर्वं साङ्ख्यशब्दः अध्यात्मविद्या इत्यर्थे पारिभाषिकशब्दः आसीत्। अत्र पञ्चशिखाचार्यस्य सूत्रम् एकमेव दर्शनं ख्यातिरेव दर्शनम् इति पञ्चशिखाचार्यस्य साङ्ख्यशास्त्रे शास्त्रप्रवर्तकस्य पञ्चशिखाचार्यस्य सूत्रमिति कथयन्ति। एकमेव दर्शनं भवति, दर्शनमपि कीदृशं, ख्यातिः दर्शनम्। अस्य अर्थः इत्थम्, अत्र पुरुषः बुद्धिः प्रधानतया द्वौ अंशौ स्तः। अत्र दर्शनं नाम बोधः, ज्ञानम्, अनुभवो वा। दर्शनं कीदृशं भवति चेत् बुद्धेः किञ्चित् दर्शनं पुरुषस्य किञ्चित् भिन्नं दर्शनम् इति न भवति। अर्थात् बुद्धौ जायमानं ज्ञानं भिन्नं, पुरुषे जायमानं ज्ञानं भिन्नम् इति तु न भवति। एकमेव तद्दर्शनं। तर्हि दर्शनं कीदृशं तत्? ख्यातिरेव दर्शनं। ख्याति नाम चित्तवृत्तेः, चित्तवृत्ति, बुद्धिवृत्तिः ख्यातिः। ख्यातिरेव दर्शनम्। तर्हि बुद्धौ यादृशवृत्तिरस्ति तादृशं दर्शनं बुद्धेरपि पुरुषस्यापि भवति इत्यर्थः। तयोः पृथक् पृथक् न भवति। पार्थक्येन नास्ति। एकमेव दर्शनं ख्यातिरेव दर्शनम् इत्युक्तम्। एतया उक्त्या किं साधितं भवति इति चेत् वृत्तिसारूप्यमेव साधितं भवति पुरुषस्य। पुरुषः वृत्तिस्वरूपः, चित्तवृत्तिः यादृशी अस्ति तत्स्वरूपः पुरुषः इति वृत्तिसारूप्यमेव साधितं भवति। ख्यातिरेव दर्शनम् इत्युक्त्वा चित्तम् अयस्कान्तमणिकल्पं सन्निधिमात्रोपकारी दृश्यत्वेन स्वं भवति पुरुषस्य स्वामिनः। चित्तं कीदृशम् इति चेत् एतत् अयस्कान्तमणिकल्पम्, अयस्कान्तमणितुल्यमस्ति एतत्। अयस्कान्तमणिः इति ज्ञायते खलु भवद्भिः? अयस्कान्तमणिः नाम मैग्नेट् इति भवति खलु, चुम्बकं, तदेव अयस्कान्तमणिः इत्युच्यते। अयस्कान्तमणिकल्पं, कल्पं नाम सदृशम् इत्यर्थः। कल्पप्रत्ययः। अयस्कान्तमणिकल्पम्, अयस्कान्तमणितुल्यम्, उपकारी दृश्यत्वेन स्वं भवति पुरुषस्य स्वामिनः। तर्हि चित्तं पुरुषस्य स्वं भवति। चित्तं पुरुषस्य स्वाधीनवस्तु भवति, पुरुषाधीनवस्तु भवति चित्तं। पुरुषः स्वामी, चित्तं स्वं। स्वं नाम तस्य द्रव्यम्, अधीनद्रव्यं स्वम् इत्युच्यते खलु। पुरुषस्य स्वं भवति। तस्य दृश्यत्वेन स्थित्वा तत् पुरुषस्य ज्ञानसाधनत्वेन स्थित्वा अपि च अत्र दृश्यमपि भवति। यथा पुरस्तात् घटः अस्ति चेत्
घटः बुद्धोऽपि सिद्ध्यति चक्षुरिन्द्रियद्वारा। एवं पुरुषं प्रति अर्थं ज्ञापयति इति कारणात् पुरुषाधीनं वस्तु तत् पुरुषस्य स्वं भवति। सन्निधिमात्रोपकारी इत्यपि अस्ति चित्तस्य अन्यत् विशेषणं सन्निधिमात्रोपकारी। पुरुषस्य सान्निध्यं प्राप्य एव उपकारी भवति पुरुषस्य। यत् चित्तमस्ति तत् पुरुषोपकारी अस्ति सान्निध्यमात्रेण। पुरुषेण तु वक्तव्यमिति नास्ति, पुरुषेण आज्ञा करणीया इति तु नास्ति, बुद्धिः स्वयं करोति। सान्निध्यमात्रेण स्वकार्यं स्वयं सम्पादयति। वयम् एवं तिष्ठामश्चेत् वयम् इच्छामो वा न वा भित्तिका आसनं पुरस्ताद् यद्यदस्ति तत्सर्वं दृश्यते, इच्छामो वा न वा। पुरुषस्य सान्निध्ये चित्तद्वारा इन्द्रियेण तत् कार्यं सिद्धं भवत्येव। तत् कथयति सन्निधिमात्रोपकारी अयस्कान्तमणिकल्पम्। अयस्कान्तमणिः किं करोति? अयसः खण्डम् आकर्षति। एवं चित्तमपि पुरुषम् आकर्षति, पुरुषं व्यामोहयति। पुरुषं व्यामोह्य स्थापयति। पुरुषं मोहयित्वा किं करोति? स्वीयं ज्ञानं पुरुषे आरोपयति। तदा पुरुषः तत् मम ज्ञानम् इति मन्यते। एतत् अत्र भवति। अस्माकं यन्त्रम् ईदृशमेव अस्ति तत्। एतत् यन्त्रं यदस्ति अन्तः तस्य साफ्ट्वेर् एवमेव निर्मितम् अस्ति। तथा शीघ्रं शीघ्रं कार्यं भवति, तद् अस्माभिः कल्पयितुमपि न शक्यते। चित्तम् अयस्कान्तमणिकल्पम्। अयस्कान्तमणिकल्पं चित्तं नाम अयः खण्डकल्पः पुरुषः। अयः खण्डकल्पः पुरुषः, अयः खण्डतुल्यः पुरुषः, चुम्बकमणितुल्यं चित्तम्। एवं अयस्कान्तमणिः अयसः खण्डं यथा आकर्षति तद्वत् चित्तमपि पुरुषम् अट्राक्ट् करोति। तस्मात् वयं सर्वे बाह्यलोके एव आकृष्टाः स्मः, बहिरेव अट्राक्षन् भवति। स्वरूपानुभवः नास्ति, स्वरूपं प्रति अस्माकम् अट्राक्षन् नास्ति। यतोहि बुद्धिः किं कृतवती अस्ति? आरम्भे एव बुद्धिः किं कृतवती? न प्रकृतिः किं कृतवती? प्रकृतिर्माया, मूलप्रकृतिः इत्युच्यते अत्रापि। मूलप्रकृतिः किं करोति? बुद्धिं प्रदत्तवती पुरुषाय। बुद्धिमात्रेण कार्यं न भवति, पञ्चज्ञानेन्द्रियाणि दत्तवती। पञ्चज्ञानेन्द्रियाणि सन्ति चेदपि कार्यं पूर्णं न भवति। कर्मेन्द्रियाणि आवश्यकानि, तदर्थं स्थूलदेहोऽपि आवश्यकः इति जातं। सर्वं प्रकृतिः एव निर्माय पुरुषाय दत्तवती, सर्वं निर्माय। एतत् किम् अस्ति? कञ्चित् बालं वा कञ्चित् अपहृत्य चोराः दूरदेशं नीत्वा तत्र सम्यक् गृहं, प्लेग्रौण्ड् इत्यादिकं दत्वा भवान् अत्र क्रीडतु, तिष्ठतु इति वदन्ति चेत् यथा भवति तथा। पुरुषस्य स्वरूपं विस्मार्य एतत् करोतु इति बुद्ध्युपस्थापितं दृश्यम् अनुभवतु पुरुषः इति प्रकृतिः मन्यते। बुद्ध्युपस्थापनार्थम् इन्द्रियाणि स्थूलदेहश्च साधनं भवति, साधनानि भवन्ति। तर्हि अत्र किमनुभवतु इति सा प्रकृतिः कथयति इति चेत् शब्दः, स्पर्शः, रूपं, रसः, गन्धः, विषयाः पञ्च एव। तान् अतिरिच्य अत्र लोके किमपि प्राप्तुं न शक्यते, अधिकं किमपि नास्ति। वयं कुत्रचित् टूर् कृत्वा यत्किञ्चित् अवलोकनं कुर्मश्चेत् दृष्टं तद्दृष्टं सर्वं दृष्टं, सप्ताहं यावत् अटितमस्माभिः। अटनं कृत्वापि अन्ततः शास्त्रदृष्ट्या तेन किं दृष्टम् इति चेत् रूपं दृष्टम्।
अन्यत् किमपि तत्र साधितं नास्ति। भोजनशालायाम् अस्माकं 50 खाद्यद्रव्याणि सन्ति अद्य इति आलोचयामः, भोजने लभ्यन्ते। अस्माकं दृष्ट्या किं भवति, वेरैटि बहु अस्ति इत्येव भवति। किन्तु शास्त्रदृष्ट्या किं भवति, अस्माभिः एकम् एव प्राप्तमस्ति, तस्य नाम रसः। विषयाः यावन्तः स्युः लोके लोकदृष्ट्या ते पञ्चसु एव अन्तर्भूता भवन्ति। अस्माकम् इच्छापि केवलम् अत्र पञ्चानां प्राप्तव्येव लोके, अन्य इच्छा नास्ति। कश्चित् ब्रूयात् तर्हि मम जाब् प्राप्तव्यमिति, जाब् अत्र कुत्र अन्तर्भवति इत्यपि पृच्छेत्। किन्तु शास्त्रे प्रधानलक्ष्यमात्रम् उक्तम्, अस्य साधनभूतम् अन्यदपि इष्टं। साध्यस्य साधनत्वेन साधनमप्यिष्टमेव अस्माकं। पुष्करिणी वा कूपः वा इष्ट एव अस्ति, किन्तु साधनेनापि यत् साध्यमस्ति तत् साध्यं नाम विषयः। अतः सः एव प्रधानतया उक्तः अस्ति। अतः ज्वाब् इत्यादिकं सर्वं शब्दस्पर्शादीन् उद्दिश्य एव भवति, अनुद्दिश्य नास्ति। तस्य पार्यन्तिकं फलम् अत्रैव पर्यवस्यति। अतः अन्ततः किम् अस्ति, शब्दस्पर्शादीनाम् आनुकूल्येन अनुभवः अस्माकं महान् सङ्कल्पः अस्ति। आनुकूल्येन अनुभवः भवेत्, तदर्थं सर्वविधव्यवस्था, योगक्षेमात्मकम् इदं जीवनम्। एतान् पञ्च अतिरिच्य अन्यम् अनुभवं प्राप्तुं वयं न इच्छामः। प्रकृतिः तथा इत्थम् अस्मान् मौढ्ये पञ्चांशान् अतिरिच्य अन्यः कश्चित् अनुभवः मम अस्तु इति कल्पना भवति। तमनुभवं यः इच्छति सः विरक्तः इत्युच्यते। विरक्तः कः, सः पञ्चसु अंशेषु सः असङ्गः, सङ्गरहितः, सः विरक्तः। सः अन्यम् अनुभवं प्राप्तुम् इच्छति, स एव अनुभवः पुरुषस्य स्वरूपानुभवः इत्युच्यते। इदानीं बुद्धि इन्द्रिय देहादिद्वारा एभिः पञ्चभिः साकं क्रीडन् अस्ति अयम्। इदानीम् इमां क्रीडां त्यज इति शास्त्रोपदेशः। बुद्ध्युपस्थापितं यदस्ति तत् सर्वम्, अथवा मायोपस्थापितं एतत् सर्वं यदस्ति तत् सर्वं त्यज। एतेन साकम् इदानीं क्रीडामस्तु, स्वरूपे अवस्थानम् आलोचय। यथा सायङ्काले माता आह्वयति पुत्रं वा पुत्रीं वा, क्रीडा पर्याप्ता, इदानीं गृहमागच्छ। तस्मात् चित्तवृत्तिबोधे पुरुषस्य अनादिसम्बन्धो हेतुः। चित्तवृत्तेः बोधे पुरुषस्य अनादिसम्बन्धः हेतुः अस्ति इति उक्तवान्। अत्र कः सम्बन्धः इति न उक्तवान् भाष्यकारः, किञ्चित् बुद्धिमान् अस्ति। अत्रैव पण्डितानां महान् विवादः अस्ति। चित्तस्य पुरुषस्य च कः सम्बन्धः? एतत् शङ्कराचार्यैः भाष्ये अत्र सम्यक् निश्चयः दीयते। योगशास्त्रस्य नैव अर्थः अस्ति। नैयायिकादयः अन्यदेव कथयन्ति। तत्र आत्ममनसोः संयोगः जायते इति तेषाम् अभिप्रायः। संयोगः सम्भवः अस्ति वा? नैयायिकानां देहेपि तन्न भवति। निरवयवस्य पदार्थस्य सावयवेन चित्तेन साकं सम्बन्धः कथं सम्भवति, अथवा सावयवस्य चित्तस्य निरवयवेन आत्मना साकं कः सम्बन्धः?
कोऽपि सम्बन्धः एव न भवति। संयोगः कुत्र? कथने सम्यक् दृश्य आत्मा अतः मनसा संयोगः भवति, सुन्दरमेव श्रूयते, किन्तु सम्यक् आलोचनं क्रियते चेत् तन्न भवति। निरवयवः आत्मा इति अङ्गीकर्तव्यम्। अस्माकं मते सावयव आत्मा इति स्वीक्रियते, सावयव आत्मा इति स्वीक्रियते चेत् तव मुखे तुत्कारं कुर्वन्ति पण्डिताः। हे मस्तु मस्तु रे, किमर्थं तुत्कारं कुर्वन्ति? किमर्थम् इति चेत् सावयवत्वे सति नश्वरत्वम् आगच्छति। नश्वरः आत्मा इति सिद्ध्यति। तस्मात् निरवयवत्वम् आत्मनः अङ्गीकर्तव्यमेव भवति, अनिवार्यम्। निरवयत्वे स्वीकृते सति चित्तेन साकं संयोगः वक्तुं न शक्यः। देहेन साकमपि न भवति, चित्तेन साकमपि न भवति। शङ्कराचार्योक्तं कः पुनः क्षेत्रक्षेत्रज्ञयोः सम्बन्धः इत्युच्यते। क्षेत्रक्षेत्रज्ञयोः कः सम्बन्धः? अत्र भाष्यकारः सम्बन्धः अस्ति इत्युक्तवान्। अरे कः सम्बन्धः अस्ति? व्यासः प्रष्टव्यः अस्ति यदि मार्गे लभ्यते। कः सम्बन्धः त्वया उक्तः अत्र? पुरुषस्य न सत्यं। तस्मात् चित्तवृत्तिबोधे पुरुषस्य अनादिसम्बन्धो हेतुः। चित्तवृत्तेः बोधः पुरुषस्य जायमानः अस्ति, तत्र हेतुः कः इति चेत् अनादिसम्बन्धः। अनादि इति सम्बन्धः कुत्रचित् शास्त्रे उक्तः नास्ति। संयोगः अस्ति, एवम् अन्यान्यसम्बन्धाः सन्ति, अनादिसम्बन्धः इति उक्तः नास्ति। अनादिकालात् प्रवृत्तः सम्बन्धः इति उक्तवान् सः। तदेव अत्र तत्त्ववैशारदी व्याख्याने स्पष्टीकृतमस्ति। सम्बन्धः कः इति चेत् सामर्थ्यसम्बन्धः वा योग्यतारूपसम्बन्धः। योग्यता का इति चेत् भोक्तृत्वयोग्यता पुरुषस्य, भोग्यत्वयोग्यता प्रकृतेः। प्रकृतिर्नाम बुद्धिः, इन्द्रियं सर्वमेव प्रकृतिः। तस्मात् भोक्तृत्वभोग्यत्वरूपसम्बन्धः अत्र वक्तुं शक्यः इति तैरुक्तम्। भोक्तृत्वरूपयोग्यता पुरुषे अस्ति, भोग्यत्वरूपयोग्यता प्रकृतेः अस्ति। स एव सम्बन्धः। अन्यः सम्बन्धः अत्र वक्तुं न शक्यते। वक्तुं यः इच्छति सः पतितो भवति, सांख्यशास्त्रदृष्ट्या, अत्र योगशास्त्रे। तस्मात् चित्तवृत्तिबोधे पुरुषस्य अनादिसम्बन्धः। तर्हि भोक्तृत्वभोग्यत्वरूपसम्बन्धः कदारभ्य अस्ति इति चेत् अनादितः अस्ति इति वक्तव्यम्। अनादिकालादस्ति इत्येव वक्तव्यं। तत्र आरम्भबिन्दुः कोऽपि वक्तुं न शक्यते। द्वैतदृष्ट्यापि सङ्गच्छते। द्वैतदृष्ट्या बहु सम्यक् भवति। कथं वक्तुं न शक्यते इति चेत् स्वप्नस्य प्रारम्भः यथा वक्तुं न शक्यते। स्वप्ने स्थितः एव स्वप्नस्य प्रारम्भं ज्ञातुं न पारयति। पारयति वा कोऽपि? स्वप्ने एव स्थित्वा स्वप्नः इदानीम् आरब्धः अस्ति तत्र इति वक्तुं न पारयति। एवमेव जागृतावस्थायां स्थित्वा जागृतावस्थायाः प्रारम्भबिन्दुः कुत्र अस्ति इति कोऽपि वक्तुं न पारयति। जागृतावस्थामपि अतिक्रम्य तिष्ठति चेत् जागृतावस्थायाः आरम्भं ज्ञातुं पारयेत्। अवस्थाम् अतिक्रम्य तिष्ठति चेत् अवस्थायाः वस्तुस्थितिम् अवगच्छति। अवस्थायामेव तिष्ठति चेत् अवस्थायाः वस्तुस्थितिं नावगच्छति। स्वप्नः मिथ्या इत्यवगमः जागृतावस्थायां न स्वप्ने। बहिरागच्छति चेत् ज्ञायते अयं स्वप्नः इति, बहिर्नागच्छति अयं स्वप्नः इति न ज्ञायते। तर्हि यत्र वक्तुं न शक्यते तत्र अनादिः इति उक्तवन्तः।
केचित् पंडिताः लोके दृश्यन्ते ब्रह्मस्वरूपं ज्ञायते किम् अधीतमस्ति किं ग्रन्थे न ज्ञायते किञ्चित् जानातु पठतु किञ्चित् स्वरूपं किं निर्वाच्यं तर्हि पंडितेनापि वक्तुं न शक्यते इत्येव अर्थः एवं कदा सृष्टेरारम्भः किञ्चित् ज्ञायते वा न ज्ञायते सृष्टिर्नाम अनादिः जानातु कोऽपि न जानाति न जानामि इति वाक्यं त्यक्त्वा अनादिः इति शब्दम् उपस्थापितवान् तावदेव सामर्थ्यं नास्ति इत्येव अर्थः अनादिशब्दप्रयोगेण वक्तुं न शक्यते इत्येव तात्पर्यम् तस्मात् अत्र बुद्धेः पुरुषस्य च योगः नाम सः भोक्तृत्व भोग्यत्व रूप संबंधेन योगः इत्यर्थः तस्मात् कारणात् बुद्धेः बोधं पुरुषः गृह्णाति पुरुषस्य चैतन्यं बुद्धिर्गृह्णाति तस्मात् बुद्धिः एक्टिव् अस्ति पुरुषसान्निध्यमेव नास्ति चेत् बुद्धिः एक्टिव् न भवति यथा शवः पेपर्वदस्ति बुद्धिः एवमत्र उच्यते वृत्तिसारूप्यम् इतरत्र अन्यान्य अवस्थासु वृत्तिसारूप्यं वृत्तिसादृश्यमेव पुरुषस्य भवति यथा वृत्ति तथा पुरुषः एकमेव दर्शनं ख्यातिरेव दर्शनं ख्यातिः बुद्धिवृत्तिः बुद्धिवृत्त्यात्मकः एव पुरुषस्य बोधः अस्तु